श्रीकृष्ण चतुर्विंशति स्तोत्रम्। ॐ क्लीं कृष्णाय नमः। केशवं कसिमथनं वासुकीर्णगसायिनं रासक्रीडाविलासाढ्यं कृष्णं वन्दे जगद्गुरुं नारायणं नरहरिं नारदादिभिरर्चितं तारकं भवबन्धनां कृष्णं वन्दे जगद्गुरुं माधवं मधुरावासं भूधरोद्धारकं विभुम् आधारं सर्वभूतानां कृष्ण वन्दे जगद्गुरुं गोविन्दमिन्दुवदनं श्रीवन्द्यचरणाम्बुजं नवेन्दीवरसङ्काशं कृष्णं वन्दे जगद्गुरुं विष्णुमुष्णिसभूषाढ्यं जिष्णुदानवमर्दनं तृष्णाभयोप्रभेतारं कृष्णं वन्दे जगद्गुरुं मधुसूदनं विधिनुतं बुद्धमानसोवासितं दधिचोरं महाभागं कृष्णं वन्दे जगद्गुरुं त्रिविक्रमं त्रिलोकेशं भवदादिबीजैर्नुतं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुं वामनं श्रीमदाकारं कामितार्थफलप्रदं रामानुजं सामलोलं कृष्णं वन्दे जगद्गुरुं श्रीधरं श्रीधरानुतं राधेया देयेर्नुतं हरिं राधाविडम्बनासक्तं कृष्णं वन्दे जगद्गुरुं ऋषिकेशं विषावासं भिषजं भवरोगिणां तुषाराद्रिसुतावन्द्यं कृष्णं वन्दे जगद्गुरुं पद्मनाभं पद्मनेत्रं पद्माहृत्पद्मबम्बरम् अद्मातो मुरलीललं कृष्णं वन्दे जगद्गुरुं दामोदरं श्यामलाङ्गं सामसूर्यविलोचनं चामीकराम्बरधरं कृष्णं वन्दे जगद्गुरुं सङ्कर्षणं वेङ्कटेशं ओङ्कारकारमव्ययं शङ्खचक्रगदापाणिं कृष्णं वन्दे जगद्गुरुं वासुदेवं व्यासनुतं भासुराभरणज्वलं दासपसणसंशक्तं कृष्णं वन्दे जगद्गुरुं प्रद्युम्नो मम्नयोमयं खद्यतो न मयार्चितं वैद्यनाथं प्रपञ्चास्यं कृष्णं वन्दे जगद्गुरुम् अनिरुद्धं ध्रुवानुतं सुधसङ्कल्पमव्ययं शुद्धो ब्रह्मानन्दं रूपं कृष्णं वन्दे जगद्गुरुं नरोत्तमं पुराणेशं मूरदानववैरिणं करुणावरुणावासं कृष्णं वन्दे जगद्गुरुम् अदक्षजं सुधालापं भूमानासवासिनम् अधिकानुग्रहं रक्ष्यं कृष्णं वन्दे जगद्गुरुं नारसिंहं दारुणास्यं क्षीरम्बुधीनिकेतनं वीराग्रेसौरमानन्दं कृष्णं वन्दे जगद्गुरुम् अच्युतं कच्छपकारमुज्ज्वलं कुण्डलज्वलं सचिदानन्दो विराढ्यं कृष्णं वन्दे जगद्गुरुं जनार्दनं घनकारं सनातनतमं विभुं विनायकपतिं नाथं कृष्णं वन्दे जगद्गुरुम् उपेन्द्रमिन्द्रवरजं कवीन्द्रनुतविग्रहं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुं हरिं सुरासुरनुतं दुरालकं दुरीक्षणं परिसंमुरसंहारं कृष्णं वन्दे जगद्गुरुं श्रीकृष्णं गोकुलावासं साकेतपुरवासिनम् आकाशो कालदिग्रूपं कृष्णं वन्दे जगद्गुरुं कृष्णस्तत्रं चतुर्विंशोमेतत् सन्नामगर्भितं। यो पठेत् प्रातरुत्थाय सर्वपापी प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। इति श्रीकृष्णचतुर्विंशतिस्तत्र वैकुण्ठाधिपति नमो नारायण चरणारविन्दे अर्पणमस्तु। हर हर शम्भो।